प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणिः। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणिः। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणिः। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणिः। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणिः। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणिः। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणिः। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणिः। प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते। प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः। त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः। प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणिः।
प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणिः प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यम् मदवनमियं बन्धुसरणिः